गातु भेषजं शन्नास्तु द्विपदे शन्नास्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीं पक्वये श्रीर्मा देवी द्युषतां कांसोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो पक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे नादित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्धिं च सर्वान् निर्नद मे गृहात् गन्धद्वारान्दुरान्दरिशान् नित्यमृष्टाङ्गरीशनीः ईश्वरीं सर्वभूतानां तामिहो पक्वये श्रियं मनसः काममाकूतिं वाजः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वाशे मे कुले मातरं पद्ममालिनीं नापस्त्वजन्तस्निग्धानि चिक्रीतवसमे गृहे ऋषदेवीं मातरं श्रियं वाशय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः आर्द्रां यःकरणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ यस्ते मन्यो विदद्वज्रसाय कसः ओजः पुष्यति विश्वमानुषक् साख्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वदा मन्युरिन्द्रो मन्युरेवासदेवो मन्युरहोता वरुणो जातवेदाः मन्युं विषैरते मानुषीर्याः पाहि नो मन्यो तपसा सजोषाः अभीः मन्यो तपसस्तवीयान् तपसा युजा विजहि शत्रूनो न मित्रः वृत्रः दस्युः च विश्वावसून्याभरात्पन्नः त्वं हि मन्यो अभिभूत्योजा स्वयंभूर्भावो अभिमातिशाः विश्वजर्षणिः सहरिः सहावानस्मात् सोजःपृतना सुधेहि अभागस्तन्नवपरेदो अस्मितवक्रत्वाद् विषस्य प्रचेदः तन्त्वा मन्यो क्रतुर्जहीलाहं स्वातनोर्बलदेयाय मेहि अयन्ते अस्युवमे शर्वाङ्पदीशीनः सहुरे विश्वधायः मन्यो वज्रिन्नभिमामावत्सहना वदस्यूर्दतपोऽध्यापेः अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना वभूरि जुहोमि ते धरुणं मध्वो अग्रमुभावुपांशु प्रथमा पिपावा त्वया मन्यो सरथमारुजन्तो हर्षमानासो धृषता मरुत्वः दिग्मेशवायुधा संशिशानाभिप्रयन्तु नरो अग्निरूपाः नग्निरिव मन्योत्विषदः सहस्रसेनानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभजस्व वेदोजो विमानो विमृतो नुदस्व सहस्रमन्यो अभिमादिमस्मे रुजन् रुणन् प्रमृडन् प्रेहि शत्रून् उग्रन्ते वाजो नन्वारुद्धे वशीवशं शेष एकचत्वम् एको बहून एको बहूनामसि मन्यमीडितो विषं युधये संशिशाधि अकृत्तरत्वया युजा वयन्द्युमन्तं घोषं रुजयाय कृण्महे विदेशकृतिन्द्रैवानमब्रवोऽस्माकं मन्यो अधिपा भवेह प्रियन्ते नाम सहदे गुणेमसि विद्वानमुत्सैन्यदा बभूथा आभूत्या सहजा विश्ववज्रसाय कसहो बिभर्ष्य विभूत उत्तरं कृत्वा